सप्तदशः सर्गः। ततः कुमुदशण्डाभो निर्मलं निर्मलोदयः। प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम्। साचिव्यमिव कुर्वन् स प्रभया निर्मलप्रभः। चन्द्रमा रश्मिभिः शीतैः सिषेवे पवनात्मजम्। सददर्श ततः सीतां पूर्णचन्द्रनिभाननां। शोकभारैरिवन्यस्तां भारैर्नावमिवाम्भसि। दिदृक्षमाणो वैदेहीं हनुमान् मारुतात्मजः। सददर्श विदूरस्था राक्षसीर्घोरदर्शनाः। एकाक्षीमेककर्णाञ्च कर्णप्रावरणान्तथा। अकर्णान् शङ्कुकर्णाञ्च मस्तकोच्छ्वासनासिकाम्। अतिकायोत्तमाङ्गीञ्च तनुदीर्घशिरोधराम्। ध्वस्तकेशीं तथा केशीं केशकम्बलधारिणीम्। लम्बकर्णललाटाञ्च लम्बोदरपयोधराम्। लम्बोष्ठीं चुबुकोष्ठीं च लम्बास्यां लम्बजानुकाम्। ह्रस्वान् दीर्घान् तथा कुब्जां विकटां वामनां तथा। कराळां भुग्नवक्त्रां च पिङ्गाक्षीं विकृताननां। विकृताः पिङ्गळाः काळीः क्रोधनाः कलहप्रियाः। कालाय स महाशूलकूटमुद्गरधारिणीः। वराहमृगशार्दूलमहिषाजशिवामुखीः। गजोष्ट्रहयपादीश्च निखातशिरसोपराः। एकहस्तैकपादाश्च खरकर्ण्यश्वकर्णिकाः। गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तथा पराः। अतिनासाश्च तिर्यङ्नासा विनासिकाः। गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः। हस्तिपादा महापादा गोपादाः पादचूलिकाः। अतिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः। अतिमात्रास्य नेत्राश्च दीर्घजिह्वानखास्तथा। अजामुखीर्हस्तिमुखीर्गोमुखी सूकरीमुखीः। हयोष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शनाः। शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः। कराळाधूम्रकेशीश्च राक्षसीर्विकृताननाः। पिबन्तीः सततं पानं सदा मांससुराप्रियाः। मांसशोणितदिग्धाङ्गीर्मांसशोणितभोजनाः। ताददर्शकपिश्रेष्ठो रोमहर्षणदर्शनाः। स्कन्धवन्तमुपासीनाः परिवार्य वनस्पतिं। तस्याधस्ताच्च तां देवीं राजपुत्रीमनिन्दिताम्। लक्षयामास लक्ष्मीवान् हनुमाञ्जनकात्मजाम्। निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजाम्। क्षीणपुण्याच्युतां भूमौ तारान् निपतितामिव। चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां। भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणां। राक्षसाधिपसंरुद्धां बन्धुभिश्च विनाकृतां। वियूथां सिंहसंरुद्धां बद्धां गजवधूमिव। चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृतां। क्लिष्टरूपामसंस्पर्शादयुक्तामिव वल्लकीं। सीतां भर्तृवशे युक्तामयुक्तां राक्षसीवशे। अशोकवनिकामध्ये शोकसागरमाप्लुतां। ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं।
ददर्श हनुमान् देवीं लतामकुसुमामिव सामलेन च दिग्धांगी वपुषा चाप्यलंकृता मृणाली पंकदिग्धेव विभाति च न भाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं संवृतां मृगशावाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनामदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन सीतामसितलोचना तां दृष्ट्वा हनुमान् सीतां मृगशावनिभेक्षणा मृगकन्यामिवत्रस्तां वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैरुवृक्षान् पल्लवधारिणः संघातमिव शोकानां दुःखस्योर्मिमिवोत्थितां तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभिनीं प्रहर्षमतुलं लेभे मारुतिः प्रेक्ष्य मैथिलीं हर्षजानि च सुश्रूणी तां दृष्ट्वा मदिरेक्षणां मुमुचे हनुमांस्तत्र नमश्चक्रे च राघवम् नमस्कृत्वा च रामाय लक्ष्मणाय च वीर्यवान् सीता दर्शन संहृष्टो हनुमान् संवृतो भवत् इत्यार्षे श्रीमद् रामायणे सुंदरकांडे सप्तदश सर्गः।